तृतीयः पाठः भ्रातृस्नेहः। अत्र के ग्रन्थाः दृश्यन्ते? इतिहासग्रन्थौ कौ? आदिकाव्यं किम्? आमुखम्। रामायणम् आदिकाव्यं भवति। अस्य कर्ता वाल्मीकिमहर्षिः भवति। काव्येऽस्मिन् बालकाण्डम्, अयोध्याकाण्डम्, आरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम्, उत्तरकाण्डं चेति 7 काण्डानि तथा 24,000 श्लोकाश्च सन्ति। अस्य काव्यस्य 24,000 संहिता इति नामान्तरम् अस्ति। रामायणे स्नेहस्य विविधान् भावान् वयं द्रष्टुं शक्नुमः। अस्मिन् पाठे किष्किन्धाकाण्डे वर्तमानः भ्रातृस्नेहविषयकः काव्यभागः स्वीकृतोऽस्ति। सम्पातिः जटायुश्च भ्रातरौ पक्षिणौ स्तः। कदाचित् तयोर्मध्ये कः उपरि डयेत इति स्पर्धा जाता। तदनु किमभवत् इति पश्यामः।